भगवान् श्री सत्यसाई सहस्रनाम स्तोत्रम्। सत्यं सुन्दररूपिणं शिवकरं सौभाग्यरत्नाकरं पर्तिक्षेत्रसमुद्भवं युतिधरं वैराग्यलीलाविभुं भक्तानां भयनाशकं शशिधरं सधर्मशीलं गुरुं नित्यानन्दकरं महागुणनिधिं ध्यायेन्मनोमन्दिरे। भगवान् श्री सत्यसाई स्तोत्रारम्भः। ओम श्री सत्यसाई परब्रह्मणे नमः। ओम श्री सत्यसाईश्वरो देव धर्म संरक्षणोद्भवः अखिलेश्वरो अखिलाधार अद्भुतोद्भुतवृत्तवान् अष्टसिद्धिप्रदो देव आत्मानन्दप्रदायकः आर्तिहरो आदिशक्ति अग्रगण्यो दुरन्धरः आत्मरूपो अजेयात्मा विश्ववन्द्य जगद्गुरुः आर्तत्राणो अचिन्त्यात्मा विश्वात्मा देवपुङ्गवः आद्यन्तरहितो साई आशापाशविनाशकः अचञ्चलो ज्योतिरूप अच्युतो अनुरूपवान् अप्रमेयो अदृशात्मा अतुलोद्भुतविग्रहः अमरो अमराधीश अभेदानन्दप्रदायकः अमृतो अमृताकार अरविन्दाक्षो अरिन्दमः अव्यक्तो व्यक्तसाईश आर्तरक्षणतत्परः आत्मतत्त्वोपदेशकः साक्षादाश्रितवत्सलः आदिदेवो सर्वशक्तः भक्तरक्षणतत्परः आनन्दभरितो साई आपद्बन्धुर्दयानिधिः इन्द्रभोगप्रदो देव यक्षगन्धर्वसेवितः ईतिभीतिहरो देव ईशानो ईप्सिताददः ईश्वरो इष्टदो शम्भुः ईशनत्रयवर्जितः ईश्वराम्बासुतो साई इष्टेष्टवरदायकः मुरगादिप्रियो देवः कालकर्ता कलाप्रियः उपदेष्टा परमोदार उदारचरितोत्तमः उद्धामो उपमातीत ऊर्जितो ऊर्जपालकः ओङ्काररूपो साईशा ओङ्कारप्रियशङ्करः ओङ्कारनिलयो देव ओङ्कारस्तुतवैभवः ऋणत्रयहरो देव ऋषिदेवगणैस्तुतः ऋजुमार्गो ऋजुकरः ऋजुमार्गोपदेशकः एकान्तप्रियो देव शान्तिसाधनतत्परः ऐश्वर्यसिद्धिदो देव औदार्यगुणसंयुतः कर्मयोगी कर्मकुशल कलिकल्मषनाशकः कलानिधिः कलाधारो कलितापहरो हरः कवीनां कविसाईश केशवो करुणाकरः कामरूपो कामहर कालदर्पहरो शिवः कुबेरो धनाध्यक्ष कामक्रोधविनाशकः कृपानिधिः कोमलाङ्गः कालातीतो महेश्वरः कालभैरवो स्रष्टा त्रिकूटस्थो कृपानिधिः कृतज्ञो पापविध्वंसी गोकर्णेशो महेश्वरः कोमलो कोमलाकार कोटिसूर्यसमप्रभः कैलासपतिर्देवः ताण्डवप्रियशङ्करः गम्भीरो गगनान्तस्थः गङ्गाधरगिरिधरः गुणातीतो गुणनिधिः षाट्गुण्यपरिपूरकः गीतामृतप्रदो देवः गोविन्दः गुणसम्भवः गायत्री जपसंसेव्य जपध्यानोपदेशकः गोपालो गोपतिर्चेत गीर्वाणगणपूजितः चतुष्षष्टिकलाकारो चतुर्वेदैस्तुतप्रभुः चैतन्यो सच्चिदानन्दः चतुरो चातुर्यदायकः चारुशीलो चारुरूपः चारुचन्द्रकलाधरः चन्द्रविभो चारुकरुणः चारुवृत्तसमन्वितः
चिदम्बरेशो चिदानन्दः चिन्मयोऽनन्त वैभवः चित्रावती तीरवासो जटाधारी महेश्वरः चित्तभ्रमहरो देवः प्रशान्तिनिलयेश्वरः जगन्मयो जगन्नाथः जगन्मोहनाकारकः जयप्रदो जाड्यहरः जनजन्मनिबर्हणः जगदीशो सृष्टिकरः जनजागृतिदायकः जरामरणवर्जितो देवः जगत्पतिजितेन्द्रियः जीवाधारो जीवरूप जनाश्रय जनार्दनः ज्योतिर्मयो ज्योतिर्लिङ्गः आत्मज्योतिर्महानिधिः तापत्रयहरो देवः तापसानां गतिप्रदः त्रिगुणात्मा त्रिकालज्ञः त्रिमूर्तिः त्रिदशेश्वरः त्रिलोकात्मा त्रिलोकेशः त्रिविक्रमदयाघनः दानशूरो दानशीलः दानधर्मपरायणः दिव्यस्वरूपो दीनबन्धुः दीनसन्तापहारकः दीनपालो दीर्घदृष्टिः दीर्घवृत्तो दयामयः देवपरात्परो देवः देवज्ञो दैत्यनाशकः द्वारकामायि निलयो धर्मक्षेत्रविहारकः दुःस्वप्नविध्वंसको देवः दृढव्रतदिगम्बरः दुर्लभो दुर्गमो दाढ्य वेदाङ्गसंस्तुतः सर्वधर्मप्रियकरः धर्मेश्वर दयापरः नटराजो नटवरः नाट्यशास्त्रविशारदः नारायणो नराकारः मधुरो मदनाशकः नारसिंहो नादबिन्दुः शेषशायी हिरण्मयः नादस्वरूपो नादकरः नानारूपधरो हरः निगमस्तुतसायीशः नित्यशुद्धो वरप्रदः नित्यानन्दो नित्यतृप्तः निराकारो निरञ्जनः नित्योत्सवो नित्यमूर्तिः निरवध्यो बुधप्रियः निराश्रयो नाशरहितः निर्मलो निर्मलात्मकः निर्विकल्पो निराबाधः निर्गुणो निरुपद्रवः निष्प्रपञ्चो निर्विकारः निस्सङ्गो देवपुङ्गवः नीलग्रीवो नीरजाक्षः नानाभाषाविशारदः पण्डितो पण्डितश्रेष्ठः भवरोगहरोऽभिषक् परब्रह्मा पशुपतिः पर्तीश्वर महेश्वरः परमात्मा पराप्रज्ञो परमानन्ददायकः पराशक्तिः परञ्ज्योतिः पापारण्यदावानलः पञ्चाक्षरो पवित्रात्मा सायिनाथो पुरातनः श्रेयो वः ज्ञानचक्षुः समस्तपरिपालकः पवनो पावनो भोक्ता पुण्यफलप्रदः परमानन्दो परातत्त्वः सर्वपापक्षयङ्करः पुराणपुरुषो देवः पञ्चतत्त्वविशारदः प्रकाशो प्रग्रहो सायी प्रत्यक्षो प्रणवाक्षरः प्रधानो प्रेरको सायी प्रीतो प्रीतिवर्तकः प्रशान्तरूपो सर्वज्ञः शान्तिसौख्यप्रदायकः प्रसादो सुप्रसन्नः प्रसन्नपरमेश्वरः प्रेमरूपो प्रेमपूर्णः सत्यप्रेमप्रदायकः प्रेमात्मा प्रेमसम्पूज्यः प्रेमबीजजगत्प्रभुः प्रेममूर्तिः प्रेमनिधिः विश्वप्रेमसमन्वितः ब्रह्मानन्दो ब्रह्मरूपः ब्रह्मज्ञानोपदेशकः ब्रह्मचारी बुधश्रेष्ठः भक्ताभीष्टफलप्रदः बृहद्भावनारूपः ब्रह्मेश हरिरूपवान् भक्तिवश्यो भाववेद्यः भक्तिदो भक्तिवर्तकः भक्तिमुक्तिप्रदो देवः भक्तमानसमन्दिरः भक्तजनमन्दारस्य भक्तसायुज्यदायकः भस्मप्रियो भस्मदाता भस्मसृष्टिकरो करः सुप्रीतो भक्तवरदः महीधरगुणालयः भवतापहरो देवः भवबन्धविदूरकः भव्यो भागवतो देवः भानुमण्डलमध्यगः भूतकृद्भुवनाधारः भार्गवो भीमसुन्दरः भाग्यप्रदो भाग्यबन्धुः भूषणो भासुरेक्षणः बन्धुरो भुवनश्रेष्ठः भयकृद्भयनाशकः
पीताम्बरोपर्तिवासः लिङ्गमूर्तिप्रदर्शकः फालनेत्रोऽपि नाकधरो कैलासाचलसञ्चरः त्रिपुरारी पार्वतीशः गहनोपनिभूषणः दामोदरो दानवारि दुःखदारिद्र्यनाशकः शूलायुधो त्रिलोकेश त्रयम्बको त्रिगुणेश्वरः भाग्याब्धिचन्द्रमो देव भारद्वाजकुलोद्भवः भक्तवत्सलो भक्तिसन्तुष्ट भक्तभावैक्यदायकः बहुरूपो विश्वरूप विश्वाधारो जगत्पतिः मङ्गलो मङ्गलाकार मदनो मधुसूदनः मनोहरो महातेज महासत्त्वो महामखः महावीर्यो महारूप वर्णाश्रमविधायकः मन्दस्मितो मधुरभाषी मनोवाचामगोचरः मन्त्रप्रियो मन्त्ररूपः सर्वमन्त्रविशारदः मन्त्रसारो तन्त्रसार शतावर्तो महीधरः महनीयो महादेव महादंष्ट्रो महाक्रमः माता पिता गुरुर्देव मायातीत महेश्वरः मोक्षदो मुक्तिरूपेश मोहमाया विनाशकः यज्ञप्रियो यज्ञपति यज्ञसंरक्षणोद्भवः यज्ञेश्वरो यज्ञपुरुषः यशस्विफलदायकः योगिवन्द्यो योगवेत्ता योगक्षेमविचिन्तकः योग्यो योगपतिर्देव यक्षकिन्नरसंस्तुतः रमणीयो साई कृष्ण रागद्वेषविवर्जितः राजीवलोचनो देव रामो रविकुलोद्भवः रङ्गनाथो साई रङ्ग युगधर्मप्रवर्तकः रागप्रियो रुद्रशक्ति रुद्रो हरिभयङ्करः लिङ्गेश्वरो लिङ्गरूप लीलामानुषविग्रहः लिङ्गोद्भवकरो देव लोकसंरक्षकेश्वरः लोकनाथो लोकबन्धुः लीलानाटकमानुषः लोकपूज्यो विश्वशक्ति लोकशोकविनाशकः लोकसंस्तुतचारित्रो सदानन्दो सुवीक्षणः वरेण्यो वरदो साई वन्द्यो वरगुणान्वितः वामनो वामनाकारः वाचस्पतिविचेतनः वरिष्ठो विदेहसञ्चारी सर्वविद्यामनोहरः विघ्नेश्वरो विघ्नहरो विद्याधारो विनायकः विनुतो विनुताकारः विबुधो विबुधप्रियः विबुधाश्रयो वेदस्रष्टः स्वस्तिरो स्वस्तिवर्धकः विशालाक्षो विरूपाक्ष विशिष्टो विनायकः विश्वम्भरो कपर्ती च विश्वमङ्गलसिद्धिदः व्यक्तवेदो साई वेद व्यापको शत्रुमर्दनः विष्णुर्नारायणो साई रामो धर्मधुरन्धरः विद्याधरो वेदपुरुषः वृत्तिसंस्कारदायकः वेदात्मा वेदाङ्ग वेदसारो विधिप्रियः वेदविद्वेदसंसेव्य वेदशास्त्रगणैस्तुतः शक्तिप्रदो शक्तिधरः शरण्यो शरणप्रियः शरणो शत्रुसंहारी शत्रुशस्त्रविमर्दनः शाश्वतो शिवशक्तीश शुभ्रो वैशुद्धशासनः शान्तिदाता नित्यशान्तो शुद्धसुज्ञानबोधकः शून्यमण्डलमध्यस्थो शुद्धाचारप्रियप्रभुः शुभो शुभकरो शेषः शुभाङ्गो शुभमङ्गलः शिष्टसेव्यो शिष्टपाल इष्टदो तुष्टिदायकः शुद्धसत्त्वो शुद्धरूप शुद्धज्ञाननिधिर्गुरुः शोभनो शुभगो साई श्यामो श्यामसुन्दरः सञ्जयो सुहृदस्वस्थः योगीश रविलोचनः शिरिडीशो शिरिडिवासः शिष्टो शिष्टजनाश्रयः पर्तिविहारी साई कृष्ण पर्तिब्रह्मा गुणालयः क्षयवृद्धिविनुर्मुक्तो क्षेत्रपालसमर्चितः श्यामहरो क्षिप्रवरद क्षेत्रज्ञो क्षामवर्जितः क्षेमदो श्रीकरो साई सकलागमसंस्तुतः सत्यप्रियो सत्पुरुषः सत्यसुन्दरविक्रमः सत्यनारायणो साई विष्णुः सद्गतिदायकः सत्यव्रतो सत्यरूपः सत्यधर्मपरायणः
सत्यसन्धो सत्यसङ्कल्पः सत्यहायो सतां गुरुः सत्यस्वरूपो सत्यभावो सत्यानन्दप्रदायकः सनातनो सायिनाथः सनातनगुणालयः सनातनसारथिदेवः सर्वसङ्कल्पसिद्धिदः सकलागमसन्दोहः वन्दितः श्रीपदाम्बुजः सत्यवाक्यो राजराजः अन्नदाता उमाप्रियः बदरीकेदारनिलयो सायी तिरुपतीश्वरः सर्वमङ्गलकरो देवः दीक्षितो दैत्यनाशकः सर्वाधारो शास्त्ररूपः सर्वशास्त्रविशारदः समर्थो समतादृष्टिः सर्वलोकहितकरः सनकादिमुनिर्वन्द्यो निष्कलङ्को महागुणः समरसो सामरस्य सर्वविद्याधिभूषणः सर्वसङ्गपरित्यागी साधु सज्जनपोषकः सुन्दरो सान्द्रकरुणः नित्यानन्दो सुदर्शनः सामगानप्रियो देवः सामगानविशारदः सव्यापसव्यमार्गस्थः समाधानी सलीक्षणः सर्वेश्वरो सर्वदेवः धर्माधारो सतां प्रियः संवर्धको सङ्गरहितो सङ्गी सङ्गवतां प्रियः सिद्धेश्वरो सिद्धिरूपः गुप्तचक्रगदाधरः सोमपो सुकृतो सूरिः नीरजाक्षो सुराधिपः सुकुमारो सदाचारी रोचको साधुपोषकः सुप्रसादो स्वप्रकाशः नियमो नित्यपावनः हिरण्यगर्भो नादब्रह्म सर्वदेवमयो गुरुः अविनाशी आश्रमस्थः महेशो सर्वपूजितः प्रतिष्ठाता मारमणः सगुणो गणपूजितः महीधरो दीनबन्धुः कालभर्ता कृपाकरः त्रेतायुगे रामरूपः द्वापरे यदुनन्दनः कलौ युगे सायिरूपः युगकर्ता युगेश्वरः मनुवंशप्रियो देवः मानुषीं तनुमाश्रितः वरो वराह वरदः देवासुरगणाश्रयः सर्वरोगक्षयकरो सर्वदोषविदूरकः ज्ञानस्वरूपो ज्ञानमूर्ति ज्ञानवैराग्यदायकः ज्ञानगम्यो ज्ञानचक्षुः ज्ञानमार्गप्रदर्शकः ज्ञानेश्वरो ज्ञानदेवः विज्ञानो ज्ञानबोधकः श्रीशैलवासो लिङ्गरूपः वेङ्कटेशो विचक्षणः क्षीराब्धिनिलयो देवः श्रीनिवासः जगत्प्रभुः व्रताधिपो परब्रह्म विरजो निर्मदोमरः देवतात्मा देवदेवः नियमाचारपोषकः विश्वदेवो ललाटाक्षः श्रीधरो देवस्तुतः गुहशान्तो निजसर्गो सर्वशक्तिसमन्वितः देवासुरेश्वरो धन्यः देवासुरगणेश्वरः व्यासो विस्तरो वाग्मे पक्षो मासतिथि प्रभुः ऋतुः संवत्सरो हेतु लवमात्रा सुविस्तरः सिद्धिद्वारो ज्ञानसारः मोक्षद्वारो त्रिविष्टपः चराचरात्म सर्वात्मा परमात्मा प्रतापवान् पद्मगर्भो ब्रह्मगर्भः महागर्भो कलानिधिः मत्स्यो कूर्मो वटो वृक्षः सुरूपश्च मनोजवः लिंगाध्यक्षो सुराध्यक्ष बीजाध्यक्षो दिशांपतिः निशाकरो वशकरः दम्भो दमयतां वरः चक्रधारी त्रिलोचक्र विश्वभ्रमणकारकः सुमनो समरसन्नाहः महासेनो व्रजाधिपः नन्दीश्वरो नन्दसुतो गोपालो गोकुलोद्भवः विचारे लोकसञ्चारी ब्रह्मचारी जनार्दनः निमित्तो नियमो नेता मृदुमार्गो हुताशनः नक्षत्रो विग्रहा बुद्धिः प्रग्रहो त्रिदशेश्वरः व्यालो सुशरणो शून्यः शिखिज्वाली जलाधिपः परीक्षको सहृदयो महोत्साहो महोदयः प्रवीणो निपुणो अभिज्ञः निष्णातो हृष्टमानसः नीलकण्ठो नेत्रदानी सर्वमतसम्मतः पूज्यो पूर्वजो पुण्यः कर्मो कर्मरतः प्रभुः महानुभावो ख्यातवृत्तः लक्ष्मी दुर्गा सरस्वती
नानारूपधरो सायी शिर्डिदेवोऽद्युतिर्धरः धर्मस्थलेशो मञ्जुनाथः उडुपीपुरगिरिधरः पळनिगिरीशो स्कन्ददेव रञ्जको रूपदायकः ऊर्ध्वरेता ऊर्ध्वलिङ्ग चारुरूपसुलक्षणः अजो दैत्यहरो धीरः मारवैरिगुणाकरः कालयोगी कालमेघः महानाथो महाविभुः बहुभूतो बहुधर दक्षयज्ञविनाशकः पद्मनाभो पद्मपाद विविधाकारशोभितः प्रजापतिः विश्वबाहुः सर्वसाधुनिसेवितः सात्विको सत्त्वसम्पूर्ण श्रीः शीलव्रतां प्रियः सर्वसिद्धिप्रदो देवः सर्वपापविनाशकः बलो बलवतां श्रेष्ठः सुमुखो नन्दिवाहनः संग्रहा निग्रह कर्ता सर्वदः सर्वतोमुखः महावेगो महिमात्मा मनोवाचामगोचरः वज्रबाहु वज्रमूर्ति वज्रे मूर्तिप्रदर्शनः पितामहा पितृरूप महालिङ्गो महारुचिः कृपावन्तो कृपानेत्र कृपापूर्णो कृपेक्षणः प्रसन्नो प्रत्ययो बुद्धिः शर्वो सर्वो शिवो ध्रुवः कलाकारो देवसिंह राजवंशविशोभितः अभिरामो रामलिङ्ग गौरीशोडमरुद्धरः शूलायुधो अग्निनेत्र चक्री चन्द्रनिभीक्षणः चर्मवस्त्रो भस्मलिप्तो चण्डीशो भुवनोत्तमः अग्रपूज्यो अग्रगण्य शिशुपालविमर्दनः मुरवैरी अगहरः शकटासुरभञ्जकः शृङ्गी शृङ्गप्रियो देवः सतानन्दो धनञ्जयः नीरजो विरजो वेत्ता वाणी वेणुविशारदः देवासुरनिर्माता देवासुररक्षकः गङ्गाधरो जाह्नवीशा न्यायशीलो सुलोचनः प्राणदो पुण्यरूपश्च प्रणवानन्ददायकः रासप्रियो रुण्डमालः राजराजेश्वरो शिवः सदानन्दो नादबिन्दु वश्यो बहुगुणाश्रयः अनिरुद्धो रुद्ररूपः रूढो रूढव्रतां प्रियः रूपः वेदसंरूपः यानो याननियन्त्रकः यशस्वी सफलः साधु मोचको साधुवर्धनः मेध्यो मेधको मेधा मृष्टो मृष्टिवतां प्रियः मृडो मृगधरो चिन्त्य मृडानीपतिनिष्ठितः मूलमूर्तिः मूलकर्ता मूलसंवर्धनप्रियः करिराजेन्द्रवरदो शौरी शूरजनाश्रयः परिष्करणो परिष्कर्तः परिवादनतत्परः परिसङ्ख्या परिकरः चक्रपाणिः युगाश्रयः विश्वमङ्गलरूपेश विश्वमङ्गलकारकः सुरोत्तमो हृषीकेश ज्ञानसिद्धिप्रदायकः चित्रावती तीरवासो पत्तिब्रह्म सदाशिवः सिद्धार्थो सङ्कटहरः सत्यं तु शिवसुन्दरः शाश्वतो शान्तिदाता च शुभाङ्गो धैर्यवर्धकः शुद्धसत्त्वस्थितो देवः शुभवस्त्रो शुभङ्करः श्रुतिस्मृतिसम्पन्ना च अभेदशिरिणीश्वरः अर्धनारीश्वरो देवः अनन्तनुतकीर्तनः अनाथनाथो साईशः कनकाम्बरशोभितः सुदर्शनो विधाता च अव्ययो जगदादिजः न्यायो नेत्रो गुरुतमः सुतपोपापवर्जितः अप्रमत्तो प्रतिष्ठात्मा समयज्ञो परिग्रहः महाकोशो स्वस्तिदाता वत्सलो भूरिदक्षिणः विनयो विरामो वीरो विरामो प्रणवाक्षरः शुभाङ्गो कुमुदो गोपः ज्योतिर्गणसुपूजितः पूर्णो गण्यो प्रशान्तश्च प्रकाशात्मा प्रतिष्ठितः वन्द्यो वश्यो सारसाक्षः मेघश्यामो मनुप्रियः धनमाङ्गल्यदाता च धर्मस्थापनतत्परः लावण्यलक्ष्मीरूपा च वसुप्रदविचक्षणः जगद्रक्षः जगत्साक्षी जगद्द्रष्टा जगत्पतिः जगत्सेव्यो जगन्नाथः वरशीलजनोत्सवः
विश्रुतात्मा जितामित्रः महातेजोधराधरः इति भगवान् श्री सत्यसाई सहस्रनामस्तोत्रम् सम्पूर्णम्। नामस्मरणं धन्योपायम् नामस्मरणं मोक्षोपायम् सद्गुरुचरणं भवभयहरणं शरणं शरणं साई चरणं शरणं शरणं साई चरणं शरणं शरणं साई चरणं। ॐ